शिवस्तवः नारायणकृतं तारकासुरसंत्रास दावानलसमावृताः शिवनाम सुधासारैः शीतला स्म किलाधुना कथस्मृतो महादेवः संसाराग्निविनाशकः अकस्मादधुना दीनान् अस्मान् पालयितुं परम् सकृपालुरनीलकण्ठः सर्वकण्टकनाशकः करोति मङ्गलं नित्यं क्षणार्धेनापि वा स्मृतः प्रतिक्षणं महादेव चरणस्मरणादराः हारः परमुदारस्ते न संसारभयातुरः त एव धन्या मान्याश्च धरणीमण्डले मुहुः ये स्मरन्ति महादेवम् उमालिङ्गितविग्रहम् अहो महदिदं भाग्यं सौभाग्यनिधिरेव नः गौरीधवोऽधुना साधु धारारूपेण संस्मृतः महादेवपदाम्भोज भृङ्गमङ्गं सुमङ्गलम् तनुत्तमाङ्गम् उत्तङ्गम् मुहुः तत्प्रणतं मुदा हरं परात्परतरं तं महानन्दसागरं स्मृत्वा नत्वापि दृष्ट्वा वा परमानन्दतं ययुः ये कृतार्थास्ते सर्वे सर्वदा सर्वमिद्धिदं शरण्यं शरणं प्राप्ताः प्राप्तैश्वर्यमहोत्सवाः यद्वारगः तुङ्गतुरङ्गकोटयो यद्वारिमत्ते भसमूहकोटयः तद्वारपालाय नमो नमो नमः स शङ्करद्वारविचारसागरः न शाम्भवानाम शुभं कदाचित् ते शोभनानां सदनं सुखानां त एव धन्यः पृथिवीतलेऽस्मिन् मान्यः सुराणां च नरेश्वराणाम् अस्माकं कृतपण्यसङ्घविभवेः अद्याधुना शङ्करे भक्तिः काचन सापि मेरुदसदृशं सूते धने निर्धनाः स्मृत्वां तं सकृदप्यपारधनभू सौभाग्यवन्तस्ततः सन्तः केऽपि किलान्तकान्तकलसत् पादाम्बुजाराधकाः सम्पूर्णकामं परमं प्रकामं निर्दग्धकामं गिरिजार्धवामम् धृतार्धसोमं समवामसोमं देवोत्तमं दैवतसार्वभौमं कृतं किमपि यत्पुरा शिवपदाम्बुजाराधनं तदेतदधुना सुखं किमपि साधुसूते मुहुः इदेन सुरधेनुभिर्न मणिनापि कल्पद्रुमैः सुधानिधिनिमज्जनैः अपि तु केवलं ते नमः शिवरहस्यान्तर्गते नारायणकृतं शिवस्तवः ॐ नमः शिवाय।
आप सभी अपने जन्म कुंडली निर्माण और विश्लेषण, हस्तरेखा, वास्तुशास्त्र, यज्ञ, शांति पाठ आदि किसी भी प्रकार की पूजा पाठ जैसे काल सर्प दोष निवारण, महामृत्युंजय जाप करवाने के लिए हमसे संपर्क कर सकते हैं। हमारा संपर्क सूत्र है 8445108265।